नारायण नारायण जय गोविंद हरे। नारायण नारायण जय गोपाल हरे। करुणापारावार वरुणालय गंभीर नारायण। नवनीरदसंकाश कृतकलिकल्मषनाशन नारायण। यमुनातीरविहार धृतकौस्तुभमणिहार नारायण। पीताम्बरपरिधान सुरकल्याणनिधान नारायण। मञ्जुलगुञ्जाभूष मायामानुषवेश नारायण। राधाधर मधुर रसिक रजनीकुलतिलक नारायण। मुरलीगान विनोद वेदस्तुत भूपाद नारायण। वारिजभूषाभरण राजीव रुक्मिणी रमण नारायण। बर्हिणि बर्हापीड नटनाटक फणिक्रीड नारायण। जलरुहदलनिभनेत्र जगदारम्भकसूत्र नारायण। वातकरजनीचर संहार करुणालय मामुद्धर नारायण। अघबकक्षय कंसारि केशव कृष्ण मुरारे नारायण। हाटक निभ पीताम्बर अभयं कुरु मे मावर नारायण। दशरथ राजकुमार दानवमद संहार नारायण। गोवर्धन गिरिरमण गोपीमानसहरण नारायण। सरयूतीरविहार सज्जन ऋषिमन्दार नारायण। विश्वामित्रमुखत्र विविध परासुचरित्र नारायण। ध्वज वज्रांकुशपाद धरणीसुत सहमोद नारायण। जनकसुत प्रतिपाल जय जय संस्कृति लीला नारायण। दशरथ वाग्रुति भार दंडक वन संचार नारायण। मुष्टिक चाणूर संहार मुनिमानस विहार नारायण। वाली निग्रह शौर्य वर सुग्रीव हितार्य नारायण। मां मुरलीकर धीवर पालय पालय श्रीधर नारायण। जलनिधि बंधन धीर रावण कंठ विदार नारायण। ताडक मर्दन राम नटगुण विविध धनाढ्य नारायण। गौतम पत्नी पूजन करुणा घनावलोकन नारायण। संभ्रम सीताकार साकेत पुर विहार नारायण। अचलोद्धृति चंचत्कर भक्तानुग्रह तत्पर नारायण। नैगमगान विनोद रक्षित सुप्रह्लाद नारायण। भारतीयतिवर शंकर नामामृतमखिलांतर नारायण।
इति श्रीमत्शङ्कराचार्यविरचित नारायणस्तोत्रम् सम्पूर्णम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुखतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषतः। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततो स्थितः। तमेव चार्च्य नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखान्दिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्यः पुण्डरीकाक्षं स्तवन्नश्चन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नं सहस्रस्य वेदव्यासो महाऋषिः छन्दोनिष्टप्तधा देवो भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामहृदयं तस्य शान्तद्देवि नियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णो दिव्यसहस्रनाम स्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टप् छन्दः। श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दन स्रष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः। शङ्खबृन्नन्दकी चक्रीति कीलकम् सार्धधन्वा गदाधर इत्यस्त्रम्
रथाङ्गपाणिरक्षोभ्यैति नेत्रम् त्रिसामगसामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् माला क्लुप्ता सनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचित्तैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयात् अरिनलिन गदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिः यदसुरनिलचन्द्र सूर्यौ च नेत्रे कर्णावासा शिरोध्यैर्मुखमपि दहनो यस्य वासोऽयमब्धिः अन्तस्थं यस्य विश्वं सुरनर खगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिवृद्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानाम् आदिभूताय बुभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनं बुधश्यामम् आयताक्षम् अलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। विश्वं विष्णुवषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेतः प्रधानपुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्ताणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भक्त प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो वृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः अग्र्यास्सा सुधा कृष्णा लोहिताक्षः प्रदर्धनः प्रभूतास्त्रिककुब्धामा भवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञा कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेतः प्रजाभवः अहः संवत्सरो व्याळः प्रत्यः सर्वदर्शनः अज सर्वेश्वर सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिस्मृतः वसुर्वसुमना सत्य समात्मा समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः
अमृता शाश्वतस्ताणुः वरारोहो महातपाः सर्वगा सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्योः चतुर्दंष्ट्रः चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनाप्रांशुरमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनित्येशवपुः श्रीमान् अमेयात्मा महाद्रिधृत् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिद्दमनोहंसः सुपन्नो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहा सन्धाता सन्धिमास्तिरः अजो दुर्मर्षणशास्ता विसृतात्मा सुरारिः गुरुर्घृतमो धामा सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारदीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ध विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृता सम्प्रमर्दनः अह संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वसृड्विश्वभुग्विभुः सत्कर्ता सत्कृता साधु जहन्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टकृच्युषिः सिद्धार्था सिद्धसङ्कल्पः सिद्धिधा सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानच्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्रा स्पष्टक्षरो मन्त्राच्चन्द्रान् सुर्भास्करद्युतिः अमृतासोद्भवो भानु शशिबिन्दुः सुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यः भवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्दिगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरोपच्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युता प्रधिता प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः सौरसौरीर्जनीश्वरः अनुकूलशतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दक्षः पद्मगर्भशरीरभृत् महर्दि वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलस्य रभो भीमः समयज्ञो अवीर्वरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमितासनः उद्भवाक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परद्धि परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः
वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणदः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणु प्रमाणम् बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्णो भूधर्मयुपो महामकः नक्षत्रनेमि नक्षत्री क्षमक्षामसमीहनः यज्ञयुज्यो महेज्यच्छा क्रतुसत्रम् सताङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखा सूक्ष्मा सुघोषा सुखतः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापना स्वापसो व्यापी नैकात्मो नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भदनेश्वरः धर्मकुद्धर्मी सदसत्सरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः कपस्तिनेमि संस्थिता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृग्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतः सोमः पुरजित्पुरुषोत्तमः विनयोजय सच्चसन्धो दासरः शाश्वताम् पतिः जीवो विनीता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्यः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदाश्रितसाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः शुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदस्वाङ्गोचित कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली अलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा कण्डपरशुः दारुणो द्रविणप्रदः दिविसृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामसामगः सामा निर्वाणम् भेषजम् विशक् सन्न्यासकृत्यमा शान्तो निष्ठा शान्तिपरायणः शुभाङ्गा शान्तिदा स्रष्टा कुमुदः कोलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीभावनः श्रीधर श्रीकर श्रेयः श्रीमल्लोकत्रयाश्रयः स्वक्षः स्वङ्गसतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्णा सर्वतच्चक्षुरणी शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अच्छिष्मानच्चिदः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः सौरिः सूरजनीश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशः हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनित्येशो पूर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोदारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्त्येत्तकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः
सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो धृप्तो धुर्धरोदापराजितः विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्तिः एकोनैकसवहकः किं यत्तद्वदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्चन्दनाङ्गदी वीरः विषमाशून्यो घृतासीरचलच्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजोदन्यः सत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्राम्भृताम्बरः प्रग्रहो निग्रहो व्यङ्ग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहा चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरितक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तु तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुन्दरा सुन्दो रत्ननाभसुलोचनः आर्गो वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरीश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्या पावनो निलः अमृतासोऽमृतवपुः सर्वज्ञा सर्वतोमुखः सुलभा सुवृता सिद्धा शत्रुजित्यत्रुतापनः न्यग्रोधो दुम्बरो स्वस्था चाणुरान्द्रनिसूदनः सहस्राची सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशः स्थूलो गुणर्निर्गुणो महान् अद्रुता सद्रुता स्वास्थ्यः प्राग्वांसो वंशवर्धनः भारवृत्कदितो योगी योगी सर्वकामदः आश्रमः श्रमणाक्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विका सत्या सत्यधर्मपरायणः अभिप्रायः प्रियारोहः प्रियकृत्प्रीतिवर्धनः विहाय सगति ज्योतिः सुरिचिहुतभुक् विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो होतभुक्भोक्ता सुखदो नैकदोऽग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदा स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरुद्रकुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगशब्दसः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः उत्तारणो दुषिकृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनाधिभूर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्माधिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः उद्गदा सद्भदाचारः प्राणदः प्रणवः पणः प्रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञे यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्याम् अन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैखनः सामगायनः देवकीनन्दन स्रष्टा क्षीती सा पापनाशनः शङ्खभृन्नन्दकी चक्री सारङ्गन्वा गदाधरः
रथाङ्गपाणिरक्षोभ्यः सर्वप्रारणायुधः सर्वप्रारणायुध ॐ नमः इति वनमाली गदी सार्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणोर्विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी सार्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणोर्विष्णुर्वासुदेवोऽभिरक्षतु। इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नं सहस्रं दिव्यानम् अशेषेण प्रकीर्तितम् य इदं शृणुया नित्यं यच्छापि परिकीर्तयेत् नाशुभं प्राप्नुयेत् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्यात् सूत्रसुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मो अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्यः सदोस्ताय सुचित् सद्गतमानसः सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेत् यस्य प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजच्च विन्दति भवत्यरोगो धुतिमान् बलरूपा गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गण्यतितरात्यासु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवश्रयो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मा सुखक्षान्ति श्रीधृतिः स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योचन्द्रार्कनक्षत्रं कं दिशो भोर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयोक्षरगराक्षसम् जगद्वसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं परिकल्पितः आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवः महाभूतानि दातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तदा साख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं बृहद्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः इति व्यास उवाच वासनात् वासुदेवस्य वासितं ते भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते
वासुदेव नमोऽस्तु ते ॐ नमः इति। पार्वत्युवाच केनोपायेन लघुना विष्णो नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। राम नाम वरानन ॐ नमः इति। ब्रह्मोवाच नमोऽस्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे ॐ नमः इति। संजय उवाच यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्ण शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्तनारायण शब्दमात्रं विमुक्तदुःखां सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि।